रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 यतेजं गिरिचलङ्करं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेदं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि घं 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 खड्गहस्तं विशिच्वरहरणं वेदाङ्गदीपं घं घं खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशहं खं खं कल्पवृक्षं मणिमयमकुटं माया स्वरूपं खं खं कालचक्रं सकलदिशयशं रामदूतं नमामि इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् सिंहनादम् अमृतकरतलम् आदि अन्त्य